गणेशपुराणम् उपासनाखण्ड षडशीतितमोऽध्यायः। शङ्करेण स्कन्दाय गणेशव्रत कथनम्। क उवाच दृष्ट्वा सा तादृशं बालं स्नेहस्नुते पयोधरा आलिलिङ्ग मुदा बालं तद्दस्तः हृदया सती तामूचे मम बालोऽयं गङ्गा गम्भीर निस्वना ममायम् इति तां प्राह वह्नेर्बालो गिरे सुता कृत्तिकाद्याश्च तां प्राहुरस्मज्जातोऽयमर्भकः अस्माकमेव बालोऽयम् इति चुक्रुशोरातुराः एवं विवदमानास्ता याता वह्नि पुरोगमाः कैलासे देवनिलये गिरीशं चन्द्रशेखरम् गौरी विवेश प्रथमं कटिन्यस्तस्वबालकाः शिवो गृहीत्वा तं स्वाङ्के शिरस्याघ्राय मन्त्रतः रमयामास परया मुदा देवस्त्रीलोचनः गङ्गावह्नि षट्स्त्रियस्ता गृहं जग्मुर्यथागतम् तन्नामकरणार्थाय ब्रह्मणं च बृहस्पतिम् आहूय शिव उचेतो नामास्य क्रियतामिति ब्रह्मा बृहस्पति ऊचतुः कार्तिके मासी जातोऽयं कार्तिकेय इति स्फुटं नामास्य प्रथमं देव पार्वती नन्दनोऽपि च शरद्वीपेयमुत्पन्नः शरजन्मा ततोऽपि च कृत्तिकाभ्योऽपि जातत्वात् कार्तिकेय इति स्मृतः यतोऽस्य मातरं षट्ताः स शान्मातुर इत्यपि अयं पुत्रस्तारकजेत् तारकं च विजेष्यति देवसेनापतिर्भावी सेनानीरिति शब्दितः तत एव महासेनः षण्मुखत्वात् षडाननः स्कन्नं त्रिवारं रेतोय तेन स्कन्दोऽयमुच्यते तयोस्तु वदतोरेवं शक्राद्या आययुःसुराः आननन्दुश्च नेमुस्तं पुपुजस्तुष्टुभुर्जगुः व्यानशे रोदसी दिव्यं वाद्यशब्दोरसातलम् ततस्ते प्रार्थयामासुः सेनान्यं प्रणिपत्य च त्रैलोक्यकण्टकं देव जहि त्वं तारकासुरम् नानाभिषेकसंभारैः सेनापत्येऽभिषिच्यतम् वैदिकैस्तान्त्रिकैर्मन्त्रीर्नानामुनिसमीरितैः ततोऽनुज्ञां गृहीत्वा ते देवा स्वस्थानमागमन् ऋषयोऽपि निरुद्योगा स्फतस्तेषु यथां पुरा सेनान्यां विद्यमानेनो न भयं विद्यते क्वचित् स बालो ववृदेत्यन्तं शुक्लपक्षे यथा शशि एकदा बालभावात् स उड्डीय शशीनं यया गृहीतुं ब्रह्मणा वारी निदृशं साहसं कुरु
बुद्ध्या बृहस्पतिशक्त्या जिगायेन्द्रं च सोऽर्भकः एकदा सुखमासीनं पार्वत्या सहितं शिवम् प्रणम्य परिपप्रच्छ सर्वकामार्थसिद्धये स्कन्दवाच पितर्मया श्राविमः कथा नानाविधा शुभाः सर्वसिद्धिकरं देव पुत्रसम्पत्प्रवर्धनम् सर्वपापहरं चैव धर्मार्थकाममोक्षदम् त्रैलोक्यस्य गुरोस्त्वत्तस्तृप्तिर्नास्ति तथापि मे वद मे सर्वशत्रूणां जयकारी व्रतं शुभम् ईश्वरवाच सम्यक् पृष्टं त्वया स्कन्द सर्वलोकोपकारकम् व्रतं तेऽहं प्रवक्ष्यामि सर्वसिद्धिकरं नृणां सर्वपापक्षयकरं धर्मार्थकाममोक्षदं सर्वशत्रुक्षयकरं पुत्रसम्पत्प्रवर्धनम् अलक्ष्मीसङ्कटहरं गणनाथस्य तोषकृत् यः करोति नरो भक्त्या स पूज्यस्त्रिदशैरपि इच्छा विहारी भवति सृष्टिस्थित्यन्तकृच्च सः दर्शनात् चान्येषां महापापं लयं व्रजेत् नात्येषां स्कन्दवरद चतुर्थीव्रत साम्यत एवमाकर्ण्यवचनं सेनानी शङ्करेरितं पुनः पप्रच्छ पितरं महिमानं व्रतस्य सः स्कन्दवाच विस्तरेण मम ब्रूहि माहात्म्यं व्रतसम्भवम् कस्मिन् मासी दिने चास्य प्रारम्भ क्रियते हर को विधि किं फलं चास्य कस्य भूत् प्रत्ययोऽस्य च एतन्मे सकलं ब्रूहि यदि तुष्टोऽसि शङ्कर सर्वलोककोपकाराय व्रतस्यास्य प्रसिद्धये सर्वलोकोपकाराय व्रतस्यास्य प्रसिद्धये इति श्रीगणेशपुराणे उपासनाखण्डे स्कन्दोपाख्याने 86तमोऽध्यायः।